ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ಇವತ್ತು ಗುರು ರಾಘವೇಂದ್ರರ ಜಯಂತಿ. ಹಾಗಾಗಿ ಇವತ್ತು ನಾನು ಶ್ರೀ ಗುರು ರಾಘವೇಂದ್ರರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಜಪಿಸ್ತಿದ್ದೇನೆ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ 108 ಬಾರಿ ಮತ್ತು ಸಂಜೆ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ಯಾವ ಫಲ ಬೇಕೋ ಆ ಫಲ ದೊರೆಯುತ್ತದೆ. ಕೆಲಸ ಕಾರ್ಯಗಳಲ್ಲಿ ಅನಾವಶ್ಯಕ ಅಡೆತಡೆಗಳು ಬರುವುದಿಲ್ಲ. ದುಃಖ ದುಮ್ಮಾನಗಳು ದೂರವಾಗುತ್ತವೆ. ನವಗ್ರಹ ಪೀಡೆ ದೂರವಾಗುತ್ತದೆ. ಸ್ಥಿರ ಬುದ್ಧಿ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಶ್ರೀರಾಮದೇವರ ಭಕ್ತಿ ಮಾಡುವ ಮನಸ್ಸು ಬರುತ್ತದೆ ಮತ್ತು ಅಧಿಕ ಪುಣ್ಯ ಫಲ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಕಣ್ಣು ಮುಚ್ಚಿ ಭಕ್ತಿಯಿಂದ ಗುರು ರಾಘವೇಂದ್ರರನ್ನು ಸ್ಮರಿಸುತ್ತಾ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ. ತಪ್ತ ಕಾಂಚನ ಸಂಕಾಶಂ ಅಕ್ಷಮಾಲಾಂ ಕಮಂಡಲುಂ ದೋರ್ಭ್ಯಾಂ ದಧಾನಂ ಕಾಷಾಯ ವಸನಂ ರಾಮ ಮಾನಸಂ ಜ್ಞಾನಭಕ್ತಿ ತಪಃ ಪೂರ್ಣಂ ಧ್ಯಾಯೇತ್ ಸ್ವಾರ್ಥ ಸಿದ್ಧಯೇ. ತಪ್ತ ಕಾಂಚನ ಸಂಕಾಶಂ ಅಕ್ಷಮಾಲಾಂ ಕಮಂಡಲುಂ ದೋರ್ಭ್ಯಾಂ ದಧಾನಂ ಕಾಷಾಯ ವಸನಂ ರಾಮ ಮಾನಸಂ ಜ್ಞಾನಭಕ್ತಿ ತಪಃ ಪೂರ್ಣಂ ಧ್ಯಾಯೇತ್ ಸ್ವಾರ್ಥ ಸಿದ್ಧಯೇ. ತಪ್ತ ಕಾಂಚನ ಸಂಕಾಶಂ ಅಕ್ಷಮಾಲಾಂ ಕಮಂಡಲುಂ ದೋರ್ಭ್ಯಾಂ ದಧಾನಂ ಕಾಷಾಯ ವಸನಂ ರಾಮ ಮಾನಸಂ ಜ್ಞಾನಭಕ್ತಿ ತಪಃ ಪೂರ್ಣಂ ಧ್ಯಾಯೇತ್ ಸ್ವಾರ್ಥ ಸಿದ್ಧಯೇ. ತಪ್ತ ಕಾಂಚನ ಸಂಕಾಶಂ ಅಕ್ಷಮಾಲಾಂ ಕಮಂಡಲುಂ ದೋರ್ಭ್ಯಾಂ ದಧಾನಂ ಕಾಷಾಯ ವಸನಂ ರಾಮ ಮಾನಸಂ ಜ್ಞಾನಭಕ್ತಿ ತಪಃ ಪೂರ್ಣಂ ಧ್ಯಾಯೇತ್ ಸ್ವಾರ್ಥ ಸಿದ್ಧಯೇ. ತಪ್ತ ಕಾಂಚನ ಸಂಕಾಶಂ ಅಕ್ಷಮಾಲಾಂ ಕಮಂಡಲುಂ ದೋರ್ಭ್ಯಾಂ ದಧಾನಂ ಕಾಷಾಯ ವಸನಂ ರಾಮ ಮಾನಸಂ ಜ್ಞಾನಭಕ್ತಿ ತಪಃ ಪೂರ್ಣಂ ಧ್ಯಾಯೇತ್ ಸ್ವಾರ್ಥ ಸಿದ್ಧಯೇ. ತಪ್ತ ಕಾಂಚನ ಸಂಕಾಶಂ ಅಕ್ಷಮಾಲಾಂ ಕಮಂಡಲುಂ ದೋರ್ಭ್ಯಾಂ ದಧಾನಂ ಕಾಷಾಯ ವಸನಂ ರಾಮ ಮಾನಸಂ ಜ್ಞಾನಭಕ್ತಿ ತಪಃ ಪೂರ್ಣಂ ಧ್ಯಾಯೇತ್ ಸ್ವಾರ್ಥ ಸಿದ್ಧಯೇ. ತಪ್ತ ಕಾಂಚನ ಸಂಕಾಶಂ ಅಕ್ಷಮಾಲಾಂ ಕಮಂಡಲುಂ ದೋರ್ಭ್ಯಾಂ ದಧಾನಂ ಕಾಷಾಯ ವಸನಂ ರಾಮ ಮಾನಸಂ ಜ್ಞಾನಭಕ್ತಿ ತಪಃ ಪೂರ್ಣಂ ಧ್ಯಾಯೇತ್ ಸ್ವಾರ್ಥ ಸಿದ್ಧಯೇ. ತಪ್ತ ಕಾಂಚನ ಸಂಕಾಶಂ ಅಕ್ಷಮಾಲಾಂ ಕಮಂಡಲುಂ ದೋರ್ಭ್ಯಾಂ ದಧಾನಂ ಕಾಷಾಯ ವಸನಂ ರಾಮ ಮಾನಸಂ ಜ್ಞಾನಭಕ್ತಿ ತಪಃ ಪೂರ್ಣಂ ಧ್ಯಾಯೇತ್ ಸ್ವಾರ್ಥ ಸಿದ್ಧಯೇ. ತಪ್ತ ಕಾಂಚನ ಸಂಕಾಶಂ ಅಕ್ಷಮಾಲಾಂ ಕಮಂಡಲುಂ ದೋರ್ಭ್ಯಾಂ ದಧಾನಂ ಕಾಷಾಯ ವಸನಂ ರಾಮ ಮಾನಸಂ ಜ್ಞಾನಭಕ್ತಿ ತಪಃ ಪೂರ್ಣಂ ಧ್ಯಾಯೇತ್ ಸ್ವಾರ್ಥ ಸಿದ್ಧಯೇ. ತಪ್ತ ಕಾಂಚನ ಸಂಕಾಶಂ ಅಕ್ಷಮಾಲಾಂ ಕಮಂಡಲುಂ ದೋರ್ಭ್ಯಾಂ ದಧಾನಂ ಕಾಷಾಯ ವಸನಂ ರಾಮ ಮಾನಸಂ ಜ್ಞಾನಭಕ್ತಿ ತಪಃ ಪೂರ್ಣಂ ಧ್ಯಾಯೇತ್ ಸ್ವಾರ್ಥ ಸಿದ್ಧಯೇ. ತಪ್ತ ಕಾಂಚನ ಸಂಕಾಶಂ ಅಕ್ಷಮಾಲಾಂ ಕಮಂಡಲುಂ ದೋರ್ಭ್ಯಾಂ ದಧಾನಂ ಕಾಷಾಯ ವಸನಂ ರಾಮ ಮಾನಸಂ ಜ್ಞಾನಭಕ್ತಿ ತಪಃ ಪೂರ್ಣಂ ಧ್ಯಾಯೇತ್ ಸ್ವಾರ್ಥ ಸಿದ್ಧಯೇ. ತಪ್ತ ಕಾಂಚನ ಸಂಕಾಶಂ ಅಕ್ಷಮಾಲಾಂ ಕಮಂಡಲುಂ ದೋರ್ಭ್ಯಾಂ ದಧಾನಂ ಕಾಷಾಯ ವಸನಂ ರಾಮ ಮಾನಸಂ ಜ್ಞಾನಭಕ್ತಿ ತಪಃ ಪೂರ್ಣಂ ಧ್ಯಾಯೇತ್ ಸ್ವಾರ್ಥ ಸಿದ್ಧಯೇ. ತಪ್ತ ಕಾಂಚನ ಸಂಕಾಶಂ ಅಕ್ಷಮಾಲಾಂ ಕಮಂಡಲುಂ ದೋರ್ಭ್ಯಾಂ ದಧಾನಂ ಕಾಷಾಯ ವಸನಂ ರಾಮ ಮಾನಸಂ ಜ್ಞಾನಭಕ್ತಿ ತಪಃ ಪೂರ್ಣಂ ಧ್ಯಾಯೇತ್ ಸ್ವಾರ್ಥ ಸಿದ್ಧಯೇ. तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसं ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुं दोर्भ्यां दधानं काषाय वसनं राममानसम्। ज्ञानभक्तितपः पूर्णं ध्यायेत् स्वार्थसिद्धये।